दशमोऽध्यायः विभूतियोगः श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदु सुडगणाः प्रभवं न महर्षयः अहमादर्हि देवाना महर्षीणां च सर्वशः यो मामजमनादिं च वेत्तिलोकमहेश्वरम् असम्मूढसमर्थ्येषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानमसम्मोह क्षमा सत्यं धमः सुखं दुःखं भवो भावो भयं चाभयमेव च अहिंसा समता तुष्टि तपोधानं यशोयशः भवन्विभावभूतानां मत्त एव पृदग्विताः महर्षयः सप्तपूर्वे चत्वारो मनवस्तता मद्भावा मानसा जाता येषां लोक इमा प्रजा एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः सोऽविकम्बेन योगेन युज्यतेनत्र संशयः अहं सर्वस्य प्रभवो मत्त सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः मच्चिता मद्गतप्राणा बोधयन्दः परस्परं कदयन्दश्च मां नित्यं तुष्यन्ति जरमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्दिते तेषामेवानुकम्बार्थम् अहमज्ञानजं तमा नाशयाम्यात्मभावस्थो ज्ञानदीपेन भास्वता अर्जुन उवाच परं ब्रह्म परं धाम पवित्रम् परमम् भवान् पुरुषं शाश्वतम् दिव्यम् आदिदेवमजं विभुम् आहु सर्वे देवर्षिर्नारतस्तदा असितो देवलो व्यास स्वयं चैव ब्रवीषि मे सर्वमेतदृतं मन्ये यन्मां वदसि केशवा नहि ते भगवन्व्यक्तिं विदुर्देवानदान वा स्वयमेवात्मनात्मानं वेत्थत्वं पुरुषोत्तमा भूतभावनभूतेश जगत्पते वक्तुमर्हस्य शेषेण दिव्या ह्यात्मविभूतयः याभिर्विभूतिभिर्लोकान् इमांस्त्वम् व्याप्य तिष्ठसि कथम् विद्यामहम् योगिम् त्वाम् सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया विस्तरेणात्मनो योगं विभूतिं च जनार्थना कदय तृप्तिर्हि शृण्वतो नास्ति मे श्री श्रीभगवानुवाच हन्दते कथयिष्यामि दिव्या ह्यात्मविभूतयः प्रधान्यतः कुरुश्रेष्ठ नास्त्यन्दो विस्तरस्य मे अहमात्मा गुडाकेश केश सर्वभूताशयस्थिता अहमादिश्च मद्यं च भूतानामन्ध एव च आदित्यानामहं विष्णु ज्योतिषां रविरंशुमान् मरीचिर्मरुतामस्मि नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेषो यक्ष रक्षसां पशूनां पावकश्चास्मि मेरुशिखरिणामहं पुरोधसां च मुख्यं मां वित्तिपार्थबृहस्पतिं सेनानीनामहं स्कन्द सरसामस्मि सागरः महर्षीणां भृगुरहम् गिरामस्म्येकमक्षरं यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थः सर्ववृक्षाणाम् देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैः स्रवसमश्वानां विद्धि माममृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानामहं वज्रं धेनुनामस्मि कामधुक् प्रजनश्चास्मि कन्दर्प सर्पाणामस्मि वासुकिः आनन्दश्चास्मि नागानां वरुणो यादसामहं पितृणामार्यमाचास्मि यमः संयमतामहम् प्रह्लादश्चास्मि दैत्यानां कालकलयतामहम् मृगाणां च मृगेन्द्रोऽहम् वैनतेयश्च पक्षिणां पवनपवतामस्मि रामशस्त्रभृतामहं मकरश्चास्मि श्रोतसामस्मि जाह्नवी सर्गाणामादिरन्धश्च मद्यं चैवाहमर्जुना अध्यात्मविद्याविद्यानां विद्यानाम् वादप्रवदतामहम् अक्षराणामकारोऽस्मि द्वन्द्वस्सामासिकस्य च अहमेवाक्षयः कालो दाताहं विश्वतो मुखः मृत्युः सर् मृत्युस्सर्वहरश्चापम् उद्भवश्च भविष्यताम् कीर्तिस्त्रीवाक्च नारीणाम् स्मृतिर्मेधा धृतिक्षमा बृहत्मा तथा सांना गायत्री छंदम मसा मगशीर्षो ऋतूना कुसुम दूत चलयताेजस्तेजस्वीनाहम जमी सत्त्वं सत्त्ववतामहं वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनामप्यहं व्यास कवीनामुशना दण्डोदमयतामस्मि दण्डो नीतिरस्मि जिगीषताम् मौनम् चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहं यच्छापि सर्वभूतानां बीजं तदहमर्जुना न तदस्ति विना यत्स्या मया भूतं चराचरम् नान्दोऽस्ति मम दिव्यानाम् विभूतीनाम् परं दप एषदुदेशतः प्रोक्तो विभूतेर्विस्तरो मया यद्यद्विभूतिमत्सत्त्वम् श्रीमदुर्जितमेव वा तत्तदेवावगच्छत्वम् मम तेजोषसम्भवम् अथवा बहुनैतेन ज्ञातेन